प्रत्यया किन्नु विहाय सन्तम् हृद्येष चिन्तारहितो हृदाख्यः कथं स्मरामस्तममेयमेकम् तस्य स्मृतिः तत्र दृढैव निष्ठा मृत्युञ्जयं मृत्युभियाश्रितानाम् अहं मतिः मृत्युमुपैति पूर्वम् अतः स्वभावात् अमृतेषु तेषु कथं पुनः मृत्युधियोऽवकाशः सर्वैर्निदानं जगतोऽहमश्च वाच्य प्रभुः कश्चिदपारशक्तिः चित्रेत्रलोक्यञ्च विलोकिता च पटप्रकाशोऽप्यभवत् स एकः आरभ्यते जीवजगत्परात्मा तत्त्वाभिधानेन मतं समस्तम् इदं त्रयं यावदहं मतिः स्यात् सर्वोत्तमा अहं मतिशून्यनिष्ठा सत्यं मृषा वा चिदिदं जडं वा दुःखं सुखं वेति मुधा विवादः अदृष्टलोकानिरहं प्रतीतिः निष्ठा विकल्पा परमाखिलेष्टा स्वरूपबुद्धिर्जगतीश्वरे च स्वरूपधीरात्मनि यावदस्ति अरूप आत्मा यदि कः प्रपश्येत् सा दृष्टिरेका अनवधिर्हि पूर्णा यत्पञ्चकोशात्मकमस्ति देहम् तदन्तरा किं भुवनं च कास्ति देहं विना पञ्चविधं तदेतत् पश्यन्ति के वा भुवनं भणन्तु शब्दादिरूपं भुवनं समस्तम् शब्दादिसत्ता इन्द्रियवृत्तिभास्या सत्तेन्द्रियाणां मनसो वशे स्यात् मनोमयं तद् भुवनं वदामः
धिया सहोदेति धियास्तमेति लोकस्ततोऽधि प्रविभास्य एषः धीलोकजन्मक्षयधाम पूर्णम् सद्वस्तु जन्मक्षयशून्यमेकम् भवन्तु सद्दर्शनसाधनानि परस्य नामाकृतिभिः सपर्याः सद्वस्तुनि प्राप्ततदात्मभावा निष्ठैव सद्दर्शनमित्यवेहि द्वन्द्वानि सर्वाणि अखिला त्रिपुट्यः किञ्चित् समाश्रित्य विभान्ति वस्तु तन्मार्गणे स्यात् गलितं समस्तम् न पश्यतां सच्चलनं कदापि विद्या कथं भाति न चेत् अविद्या विद्यां विना किं प्रविभात्य विद्या द्वयं च कस्येति विचार्य मूल स्वरूपनिष्ठा परमार्थविद्या बोद्धारमात्मानमजानतो यो बोधस्य किं स्यात् परमार्थबोधः बोधस्य बोध्यस्य च संश्रयं स्वम् विजानतः तद्वितयं विनश्येत् निद्रा न विद्या ग्रहणं न विद्या गृह्णाति किञ्चिन्न यथार्थबोधे निद्रापदार्थग्रहणेतरा स्यात् चिदेव विद्या विलसन्त्यशून्या सत्याश्चिदात्मा विविधाकृतिश्चित् सिद्ध्येत् पृथक् सत्यचितो न भिन्ना भूषा विकाराः किमु सन्ति सत्यम् विना सुवर्णं पृथगत्र लोके तद्युष्मदोरस्मदि सम्प्रतिष्ठा तस्मिन् विनष्टे स्मतिमूलबोधात् तद्युष्मदस्मन्मतिवर्जितैका स्थितिर्ज्वलन्ती सहजात्मनः स्यात्
भूतं भविष्यच्च भवत्स्वकाले तद्वर्तमानस्य विहाय तत्त्वम् हास्यान किं स्यात् गतभाविचर्चा विनैकसंख्यां गणनेव लोके क्व भाति दिक्कालकथा विनास्मान् दिक्काललीलेह वपुर्वयं चेद् न क्वापि भामो न कदापि भामो वयं तु सर्वत्र सदा च भामः देहात्मभावे ज्ञजडौ समानौ एकस्य देहे हृदि दीप्त आत्मा आक्रम्य देहं च जगच्च पूर्णः परस्य मेयं तनुमात्रमात्मा अज्ञस्य विज्ञस्य च विश्वमस्ति पूर्वस्य दृश्यं जगदेव सत्यम् परस्य दृश्याश्रयभूतमेकम् सत्यं प्रपूर्णं प्रविभात्यरूपम् विधे प्रयत्नस्य च कोऽपि वादः तयोर्द्वयोर्मूलमजानतां स्यात् विधे प्रयत्नस्य च मूलवस्तु संजानतां नैव विधिर्न यत्नः यदीशितुर्वीक्षणम् ईक्षितारम् अवीक्ष्य तन्मानसिके क्षणं स्यात् न द्रष्टुरन्यः परमो हि तस्य वीक्षास्वमूले प्रविलीय निष्ठा आत्मानमीक्षेत परं प्रपश्येत् इत्यागमोक्तेः सुलभो न भावः नात्मैव दृश्यो यदि काकथेशे स्वयं तदन्नीभवनं तदीक्षा धिये प्रकाशं परमो वितीर्य स्वयं धियोऽन्तः प्रविभाति गुप्तः धियं परावर्त्य धियोऽन्तरेऽत्र संयोजनात् नेश्वरदृष्टिरन्या न वक्ति देहोऽहमिति प्रसुप्तौ
न कोऽपि नाभूवमिति प्रवक्ति यत्रोदिते सर्वमुदेति तस्य धियाहमः शोधय जन्मदेशम्। देहो न जानाति सतो न जन्म देहप्रमाणः अन्यः उदेति मध्ये अहङ्कृति ग्रन्थि विबन्ध सूक्ष्म शरीरचेतो भवजीवनामा। रूपोद्भवो रूपततिप्रतिष्ठो रूपाशनो धूतगृहीतरूपः स्वयं विरूपः स्वविचारकाले धावति अहङ्कारपिशाच एषः। भावेऽहमः सर्वमिदं विभाति लयेऽहमो नैव विभाति किञ्चित्। तस्मादहं रूपमिदं समस्तम् तन्मार्गणं सर्वजयाय मार्गः। सत्यास्थितिर्नाहमुदेति यत्र तच्चोदयस्थानगवेषणेन विना न नश्येत् यदि तन्न नश्येत्। स्वात्मैक्यरूपा कथमस्तु निष्ठा कूपे यथा गाढजले तथान्तर् निमज्य बुद्ध्याशितया नितान्तम्। प्राणञ्च वाचञ्च नियम्य चिन्वन् विन्देत् निजाहङ्कृतिमूलरूपम्। मौनेन मज्जन्मनसा स्वमूला चर्चैव सत्यात्मविचारणं स्यात्। येषोऽहम् एतत् न मम स्वरूपम् इति प्रमा सत्यविचारणाङ्गम्। गवेषणात् प्राप्य हृदन्तरं तत् पतेदहन्ता परिभुग्नशीर्षा। अताहमन्यस्फुरति प्रकृष्टम् नाहङ्कृतिः तत्परमेव पूर्णम्। अहङ्कृतिं यो लसति ग्रसित्वा किं तस्य कार्यं परिशिष्टमस्ति।
किञ्चित् विजानाति सनात्मनोऽन्यत् तस्य स्थितिं भावयितुं क्षमः कः। आहस्फुटं तत्त्वमसीति वेदः तथाप्यसम्प्राप्य परात्मनिष्ठाम् भूयो विचारो मतिदुर्बलत्वम् तत्सर्वदा स्वात्मतया हि भाति। न वेद्म्यहं माम् उत वेद्म्यहं माम् इति प्रवादो मनुजस्य हास्यः। दृग्दृश्यभेदात् किमयं द्विधात्मा स्वात्मैकतायां हि धियां न भेदाः। हृत्प्राप्य सद्धाम निजस्वरूपे स्वभावसिद्धे अनुपलभ्य निष्ठाम् मायाविलासः सदसत्स्वरूपा विरूपनानैकमुखप्रवादाः। सिद्धस्य वित्तिः सत एव सिद्धिः स्वप्नोपमानाः खलु सिद्धयोन्याः। स्वप्नप्रबुद्धस्य कथं नु सत्यः सति स्थितः किं पुनरेति मायाम्। सोऽहं विचारो वपुरात्मभावे साहाय्यकारी परमार्गणस्य स्वात्मैक्यसिद्धौ स पुनर्निरर्थः। यथा नरत्वप्रमितिर्नरस्य द्वैतं विचारे परमार्थबोधे अद्वैतमित्येष न साधुवादः। गवेषणात् प्राक् दशमे विनष्टे पश्चाच्च लब्धे दशमत्वमेकम्। करोमि कर्मेति नरो विजानन् बाध्यो भवेत् कर्मफलं च भोक्तुम्। विचारधूता हृदि कर्तृता चेत् कर्मत्रयं नश्यति सैव मुक्तिः। बद्धत्वभावे सति मोक्षचिन्ता बन्धस्तु कस्येति विचारणेन। सिद्धे स्वयं स्वात्मनि नित्यमुक्ते
क्व बन्धचिन्ता क्व च मोक्षचिन्ता रूपिण्यरूपिण्युभयात्मिका च मुक्तिस्त्रिरूपेति विदो वदन्ति इदं त्रयं या विविनक्ति अहं धीः तस्या प्रणाशः परमार्थमुक्तिः। सद्दर्शनं द्राविडवाङ्निबद्धम् महर्षिणा श्रीरमणेन शुद्धम् प्रबन्धमुत्कृष्टममर्त्यवाण्याम् अनोद्यवासिष्ठमुनिर्व्यतानीत् सत्तत्त्वसारं सरलं दधाना मुमुक्षुलोकाय मुदं ददाना अमानुषश्रीरमणीयवाणी मयूकबिद्धिः मुनिवाक्विभाति।